तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव तस्मान्नार्हावयम् हन्तुम् धार्तराष्ट्रान् स बान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव